ओम महेद्यो प्रतिवेचन यज्ञं मे मिक्षदा व्यवृधाम्ना भरेमभिः सर्वसिद्धे च धीमहि तन्नो धरा प्रचोदयात्। ओम या फलेरिया बलहपुष्पाया सुष्मने बृहस्रोधास्थानमञ्जन्तुगुम्मसः लमृतत्वात्ने गन्धं परिकल्पयामि हमाकात्वात्ने पुष्पं कल्पयामि यं वायुतत्वात्ने धूपं परिकल्पयामि। बृहस्पतिः द्रवन्देन्द्रस्याग्निश्चराष्ट्रन्दारयतां ध्रुवम्। ओम धनुर्धराय विद्महे सर्वसिद्धे च धीमहि तन्नो धरा प्रचोदयात्। ओम ओषधे संबंधे सोमेन दाराज्ञा यस्मे करोति ब्राह्मणस्य गुणराजन् वारयामसे। ओम हिरण् डिलीट नहीं करो फिर नहीं लेना ओके ना। ओम ध्रुवाध्यो ध्रुवा पृथिवी ध्रुवं विश्वं मिदं जगतो ध्रुवाः पर्वता इमे। ओम हिरण्यरूपस हिरण्यसन्द्रगवान्नवाच्छेद हिरण्यवर्णः हिरण्ययात्पर्योनेर्षिद्ध्या हिरण्यदादध्यन्नमस्मै सहिरत्नानि दाशुषे सुवासविधापकः तं भागं चित्रमीमहे। ओषधसंबन्धे सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तगुन् राजन् वारयामदे आकृष्णे यथा वर्तमानो निवेशनं समर्थञ्च हिरण्येन सुधार्देन देवो याद्भो नान्व्यपस्यन्। ओम अग्न्यन्धोतं वृणीमहे होतारं विश्वेसो आस्येकिंसकृतम्। ओम बर्भदेवा विजाजलः इन्द्रैवेह द्रवस्तिष्ठ इह राष्ट्रमुधारय अभिदिष्टप्रधन्यतः अधरे सन्तु शत्रवः इन्द्रैवाह वृत्रः तिष्ठ अपः क्षेत्राणि सञ्जयन् इन्द्रयेण वधेतरतो द्रवं द्रवेण हविषा तस्मै देवादिभ्रवन् अयं च ब्रह्मणस्पतिः अयं मुहूर्तस्मुहूर्तोऽस्तु एतस्मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यंत अनुकूल्यता बलसिद्धिरस्तु। ओम तदेव लग्नं तदनं तदेव धाराबलं चन्द्रबलं तदेवाः विद्याबलं दैवबलं तदेव लक्ष्मीपते गृहो स्मरामि। ఏమండి ఆ కూష్మాండాన్ని కొట్టండి. कूष्मांड देवता कूष्मांड फलम मोक्षवा यजमानस्याः
मां रक्ष आयुकर्ता पुष्टिकर्ता दुष्टिकर्ता वृद्धिकर्ता क्षेमकर्ता ऐश्वर्यकर्ता आरोग्यकर्ता कल्याणकर्ता भवानेन कूष्माण्डा महाधने धनं मेषुदान् देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं सश्वाजापि गोरधं प्रजानां भवतमादा आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीशानां सूर्याभां श्रयमेश्वरे ओम हिरण्यभात्रमधो आभूर्णन्ताद्भ्योसानिधि एकधां ब्रह्मणपहरति एकदविजमानाय आयुस्तेजो दधाति मंगलनीराजदेवन्द्रेषु दाचूर्णं समर्पयामि नमस्करोमि नमस्कारान् समर्पयामि माता महाराज्ञी की जय जय सर्वार्थ साधके शरण्ये त्र्यंबके गौरी नारायणे नमोस्तुते वास्तो अश्वदे प्रतिहानि अस्मान् च वेषो अनमेव भवानः यत्वे महे प्रदन्नो जस्वन्न एतदश्वदे आयतनवान् भवते शक्रप्रविद्वां रथस्रः तमेवं विद्वान् अमृतः भवते नान्यपन्था अयनाय विद्यते राजाधिराजाय प्रसह्य साहिने नमा वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मक्ष्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओं स्वस्ति स्वाम्राज्यं भौज्यं स्वराज्यं वैराज्यं पारमेष्ट्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्या ईशाः सार्वभौमः सार्वायुषः आन्धाता परार्तात् पृथिव्यै समन्तपर्यन्ताय एकरानिधे नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयातु महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयातु शेषवस्त्रधारण मुहूर्तः सुमुहूर्तो अस्तु सुप्रतिष्ठितमस्तु नीलतो यदमध्यश्च दिद्दिल्लेके बभास्वरः नीवारशोकमर्तन्वे पीताभा हलो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराज वै श्रवणाय महाराजाय नमः ओं स्वस्ति ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं तत्पुरो नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्तं वहिर्कारस्तमिन्द्रस्तं रुद्रस्तं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापतिः सन्तताप आपो ज्योतिरसोमृतं ब्रह्मभूर्भुवस्सु वरो ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्य पृथिवी सस्यशालिनी देशोऽयं शोभरहिता ब्राह्मणाः सन्तु निर्भया अपुत्राः पुत्रिणः सन्तु सौत्रिणः लोककल्याणमस्तु सर्वे जनाः सुखिनो भवन्तु सर्वव्याधि निवारणा सिद्धिरस्तु
సంకల్పిత కార్య సిద్ధిరస్తు. తెలంగాణ మహాతల్లి సంపూర్ణ అనుగ్రహ సిద్ధిరస్తు. తదాస్తు విజయోస్తు. ఓం యో వైతాం బ్రహ్మణో వేద అమృతేన వృతాం పురీం తస్మై బ్రహ్మ చ ఆయుం కీర్తిం ప్రజాం దదుః భాగధేయేనైవైనం ప్రణయతి బ్రాహ్మణ ఆరుషేయ బుద్ధరేతు బ్రాహ్మణో వై సర్వా దేవతాః సర్వాభిరేవైనం దేవతాభిరుద్ధరతి యావతేర్వై వసంతి తస్మాత్ బ్రాహ్మణేభ్యో వేరవిభ్యో దివే దివే నమస్కూర్యానాశ్లీలం కీర్తయే దేత ఏవ దేవతా ప్రీణాతి శతమానం భవతి శతాయు పురుషస్య దేవేంద్రియే ఆయుష్యేవేంద్రియే ప్రతిష్టతి యజమానస్య అస్య ఇష్టకామ్యన సిద్ధిరస్తు తదాస్తు. శీఘ్రమేవ రాష్ట్ర అభివృద్ధి ప్రాప్తిరస్తు తదాస్తు. యజమానస్య గోత్రాభివంశాభివృద్ధిరస్తు తదాస్తు. లోకా సమస్తా సుఖినో భవంతు.